सं तं तं त्वं वं मं मं हं हं सं सं तं तं यं यं जिं जिं द्रिं ध्रिं द्र द्र त्रि त्रि द्रवय द्रवय। ॐ नमो भगवते भगवते श्रीमते जलाभिषेकं करोमि स्वाहा। ॐ नमः श्रीविद्रामाय नमः। ॐ नमो भगवते श्रीमते श्री मुनीश्वरनाथ तीर्थंकराय श्री पार्श्वनाथ तीर्थंकराय दास प्रधान पत्राय स्वयं स्वयं उदय सिद्धाय रुद्राय परमात्माने परम सुखाय त्रैलोक्य प्राप्ताय अनंत संसार चक्र बंधनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत विज्ञान सुखाय सिद्धाय बुद्धाय त्रैलोक्य सत्य ज्ञानाय सत्य ब्रह्मे धर्मेन्द्र गुणानंद मंडिताय ऋषिका श्रावक श्राविका प्रमुख चतुर्थ प्रार्थनाय घाति कर्णाशनाय घाति कर्णाशनाय शांतिधारा संघर्ष परम पूज्य मुनि गुंजर आचार्य भगवान आदि सागर की परंपरा आचार्य भगवान महावीर कीर्ति जी आचार्य सागर जी तपस्या आचार्य भगवान सन्मति सागर जी आचार्य सागर जी आचार्य भगवान सूर्य सागर चतुर्थ संघर्ष शांतिधारा कर्तारस्य परिवारस्य सुशील जी आग्रेकर निवासी अमरावती सर्वमनोकामना परिपूर्णयन्तम्। अस्माकं छिन्द बिन्द बिन्द व्रतवय छिन्द बिन्द बिन्द अतिकाम छिन्द बिन्द बिन्द प्रतिकाम छिन्द बिन्द बिन्द क्रोधम छिन्द बिन्द बिन्द अग्निवय छिन्द बिन्द बिन्द सर्वशत्रुवय छिन्द बिन्द बिन्द। ओम सुदर्शन महाराज चक्रवर्ती योगदा सर्ववीर शांति कुरु कुरु सर्वजनानंदनम सर्वव्यानंदनम कुरु कुरु सर्वकुलानंदनम कुरु सर्वब्राह्मणगणकेटमटमटन्दोकासानं लोकेषु पुराहितं वर्धितम् अभयसिंह आरोग्ये तस्तु विजयति शिवबन्धु श्री नित्यारोग्यमस्माकं शांतिधारा कर्तारस्य सुशील कुमार जी आगरेकर अमरावती निवासी सर्वमनोकामना पूर्ण पूर्णयतं। पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोत्रनाथ श्री समुद्रमलाय आरोग्येश्वर विरस्तु। ओम नमो संपूर्ण कल्याण मंगल रूप सुखता भवतु। श्री चंद्रप्रभो वासपूज्य मंदिवर्धमान नेमिनाथ पार्श्वनाथ इत्यभ्यो नमः। ओम नमो भगवते कृष्णा शेष दोष कल्मषा तेजो मुक्ते नमः। शांतिनाथा शांतिकरा सर्वविघ्न प्रशासनाय सर्वरोगो मृत्यु विनाशनाय सर्वशामरणामरणाशनाय ओम वाम असि आहुता नमः। सर्वदेशस्य चतुर्थ संघर्ष सर्वविघ्न तथैव शांतिधारा आग्रेकर परिवारस्य पुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं अरस्य अवसानाभित्याय नमो र्यन्तं सर्वशान्ति कुरु कुरु स्वाहा। पूजकानां प्रतिपालकानां यतीन्द्र तपोजनानां देशशुराष्ट्रेषु करोतु राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र।